च य इमम् धर्म्यम् संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः अध्येष्यते च यः इमम् धर्म्यम् संवादम्

ज्ञानयज्ञेन तेनाहम् ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः इष्टस्यामिति मे मतिः अध्येष्यते च य संवादमावयोः अध्येष्यते च य संवादमावयो ज्ञानयज्ञेन तेनाह तेनाहमिष्टस्यामिति मे मतिः ज्ञानयज्ञेन तेनाहमिष्टस्यामिति मे मतिः अध्येष्यते च य इमम् धर्म्यम् संवादमापयोः ज्ञानयज्ञेन मिष्टस्यामिति मे पतिः अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहमिष्टस्यामि